ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ, ಶುಭೋದಯ ಸ್ನೇಹಿತರೆ. ಇವತ್ತು ಹೋಳಿ ಹಬ್ಬ, ಹುಣ್ಣಿಮೆ ಕೂಡ, ಹೋಳಿ ಹುಣ್ಣಿಮೆ ಅಂತ ಹೇಳಿ ಕರಿತೀವಿ. ನಿನ್ನೆ ವಿಶೇಷವಾಗಿ ನಿನ್ನೆಯಿಂದ ಪ್ರಾರಂಭ ಆಗಿರುವಂಥದ್ದು ಅಂದರೆ ಈ ಒಂದು ಹೋಳಿ ಹಬ್ಬ ನಮಗೆ, ಅಥವಾ ಹೋಳಿ ಹುಣ್ಣಿಮೆ ಅಂತ ಏನು ಹೇಳ್ತೀವಿ, ಭಾನುವಾರ ಮಧ್ಯಾಹ್ನ ನಮಗೆ ಅಂದರೆ ಬೆಳಗ್ಗೆ 9:54ರವರೆಗೂ ಕೂಡ ಚತುರ್ದಶಿ ಇತ್ತು. ತದನಂತರ ನಮಗೆ ಹುಣ್ಣಿಮೆ ಪ್ರಾಪ್ತವಾಗಿರುವಂಥದ್ದು. ಈ ಹುಣ್ಣಿಮೆ ನಮಗೆ ಇಂದು 12:29ರವರೆಗೆ ಕೂಡ ಇದೆ. ತದನಂತರ ನಮಗೆ ಪಾಡ್ಯ ಬರುತ್ತೆ. ಈ ಒಂದು ಹೋಳಿ ಹುಣ್ಣಿಮೆಯ ದಿನ ವಿಶೇಷವಾಗಿ ಉದಯ ಕಾಲದಲ್ಲಿರುವಂಥ ದಿನ, ಹಾಗಾಗಿ ಇದನ್ನು ಕೂಡ ಹೋಳಿ ಹುಣ್ಣಿಮೆ ಅಂಥೇಳಿನೇ ನಾವು ಕರಿತೀವಿ. ಉತ್ತರ ಪಾಲ್ಗುಣಿ ನಕ್ಷತ್ರದಲ್ಲಿ ವಿಶೇಷವಾಗಿ ವೃದ್ಧಿಯೋಗದಲ್ಲಿ ನಮಗೆ ಈ ಸರಿ ಹುಣ್ಣಿಮೆ ಅನ್ನುವಂಥದ್ದು ಪ್ರಾಪ್ತವಾಗಿದೆ ಅನ್ನುವಂಥದ್ದು. ಹಾಗಾಗಿ ಈ ದಿನ ವಿಶೇಷವಾಗಿ ಮಹಾಲಕ್ಷ್ಮಿಯ ಒಂದು ವಿಶೇಷ ಸ್ತೋತ್ರವನ್ನು ನಿಮಗೆ ಪಾರಾಯಣವನ್ನು ಮಾಡ್ತಾಯಿದ್ದೀನಿ. ಈ ಮಹಾಲಕ್ಷ್ಮಿ ಸ್ತೋತ್ರ ಸ್ಕಂದ ಪುರಾಣದಲ್ಲಿ ಬರುವಂಥ ಲಕ್ಷ್ಮೀ ಸಹಸ್ರನಾಮ ಸ್ತೋತ್ರದಿಂದ ಆಯ್ದಂಥ ಸ್ತೋತ್ರ ಅಂತ ಹೇಳಿ ವಿಶೇಷವಾಗಿ ಸುಖ ಸಿದ್ಧಿಯನ್ನು ನೀಡುವಂಥ ಒಂದು ಸ್ತೋತ್ರ ಅಂತ ಹೇಳುವಂಥದ್ದು. ಈ ಒಂದು ಶ್ಲೋಕವನ್ನು ನಿಮ್ಮ ಕಷ್ಟ ಕಾರ್ಪಣ್ಯಗಳನ್ನೆಲ್ಲ ದೂರ ಮಾಡಿ ಮಹಾಲಕ್ಷ್ಮಿ ನಿಮಗೆ ಸುಖ ಸಿದ್ಧಿಗಳನ್ನು ಕರುಣಿಸಲಿ ಅಂತ ಹೇಳಿ ಪ್ರಾರ್ಥನೆಯನ್ನು ಮಾಡ್ತಾ ಶ್ಲೋಕ ಪಾರಾಯಣವನ್ನು ಮಾಡ್ತಾ ಇದ್ದೇನೆ. 108 ಬಾರಿ ಶ್ಲೋಕ ಪಾರಾಯಣ ಮಾಡ್ತಾ ಇದ್ದೇನೆ. ಡಿಸ್ಕ್ರಿಪ್ಷನಲ್ಲಿ ಶ್ಲೋಕವನ್ನು ಕೊಟ್ಟಿರ್ತೇನೆ, ತಾವು ಕೂಡ ಚೆಕ್ ಮಾಡಿ ನನ್ನ ಜೊತೆನೇ ಪಾರಾಯಣವನ್ನು ಮಾಡಬಹುದು. ಬನ್ನಿ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ಪದ್ಮನಾಭಪ್ರಿಯಾಂ ದೇವೀಂ ಪದ್ಮಾಕ್ಷೀಂ ಪದ್ಮವಾಸಿನೀಂ ಪದ್ಮವಕ್ತ್ರಾಂ ಪದ್ಮಹಸ್ತಾಂ ವಂದೇ ಪದ್ಮಾಮಹರ್ನಿಶಂ ಪೂರ್ಣೇಂದುವದನಾಂ ದಿವ್ಯರತ್ನಾಭರಣಭೂಷಿತಾಂ ವರದಾಭಯಹಸ್ತಾಢ್ಯಾಂ ಧ್ಯಾಯೇತ್ ಚಂದ್ರಸಹೋದರಿಂ ಇಚ್ಛಾರೂಪಾಂ ಭಗವತಃ ಸಚ್ಚಿದಾನಂದರೂಪಿಣೀಂ ಸರ್ವಜ್ಞಾಂ ಸರ್ವಜನನೀಂ ವಿಷ್ಣುವಕ್ಷಸ್ಥಲಾಲಯಾಂ ದಯಾಲುಮನಿಶಂ ಧ್ಯಾಯೇತ್ ಸುಖಸಿದ್ಧಿಸ್ವರೂಪಿಣೀಂ. ಪದ್ಮನಾಭಪ್ರಿಯಾಂ ದೇವೀಂ ಪದ್ಮಾಕ್ಷೀಂ ಪದ್ಮವಾಸಿನೀಂ ಪದ್ಮವಕ್ತ್ರಾಂ ಪದ್ಮಹಸ್ತಾಂ ವಂದೇ ಪದ್ಮಾಮಹರ್ನಿಶಂ ಪೂರ್ಣೇಂದುವದನಾಂ ದಿವ್ಯರತ್ನಾಭರಣಭೂಷಿತಾಂ ವರದಾಭಯಹಸ್ತಾಢ್ಯಾಂ ಧ್ಯಾಯೇತ್ ಚಂದ್ರಸಹೋದರಿಂ ಇಚ್ಛಾರೂಪಾಂ ಭಗವತಃ ಸಚ್ಚಿದಾನಂದರೂಪಿಣೀಂ ಸರ್ವಜ್ಞಾಂ ಸರ್ವಜನನೀಂ ವಿಷ್ಣುವಕ್ಷಸ್ಥಲಾಲಯಾಂ ದಯಾಲುಮನಿಶಂ ಧ್ಯಾಯೇತ್ ಸುಖಸಿದ್ಧಿಸ್ವರೂಪಿಣೀಂ. ಪದ್ಮನಾಭಪ್ರಿಯಾಂ ದೇವೀಂ ಪದ್ಮಾಕ್ಷೀಂ ಪದ್ಮವಾಸಿನೀಂ ಪದ್ಮವಕ್ತ್ರಾಂ ಪದ್ಮಹಸ್ತಾಂ ವಂದೇ ಪದ್ಮಾಮಹರ್ನಿಶಂ ಪೂರ್ಣೇಂದುವದನಾಂ ದಿವ್ಯರತ್ನಾಭರಣಭೂಷಿತಾಂ ವರದಾಭಯಹಸ್ತಾಢ್ಯಾಂ ಧ್ಯಾಯೇತ್ ಚಂದ್ರಸಹೋದರಿಂ ಇಚ್ಛಾರೂಪಾಂ ಭಗವತಃ ಸಚ್ಚಿದಾನಂದರೂಪಿಣೀಂ ಸರ್ವಜ್ಞಾಂ ಸರ್ವಜನನೀಂ ವಿಷ್ಣುವಕ್ಷಸ್ಥಲಾಲಯಾಂ ದಯಾಲುಮನಿಶಂ ಧ್ಯಾಯೇತ್ ಸುಖಸಿದ್ಧಿಸ್ವರೂಪಿಣೀಂ. ಪದ್ಮನಾಭಪ್ರಿಯಾಂ ದೇವೀಂ ಪದ್ಮಾಕ್ಷೀಂ ಪದ್ಮವಾಸಿನೀಂ ಪದ್ಮವಕ್ತ್ರಾಂ ಪದ್ಮಹಸ್ತಾಂ ವಂದೇ ಪದ್ಮಾಮಹರ್ನಿಶಂ ಪೂರ್ಣೇಂದುವದನಾಂ ದಿವ್ಯರತ್ನಾಭರಣಭೂಷಿತಾಂ ವರದಾಭಯಹಸ್ತಾಢ್ಯಾಂ ಧ್ಯಾಯೇತ್ ಚಂದ್ರಸಹೋದರಿಂ ಇಚ್ಛಾರೂಪಾಂ ಭಗವತಃ ಸಚ್ಚಿದಾನಂದರೂಪಿಣೀಂ ಸರ್ವಜ್ಞಾಂ ಸರ್ವಜನನೀಂ ವಿಷ್ಣುವಕ್ಷಸ್ಥಲಾಲಯಾಂ ದಯಾಲುಮನಿಶಂ ಧ್ಯಾಯೇತ್ ಸುಖಸಿದ್ಧಿಸ್ವರೂಪಿಣೀಂ. ಪದ್ಮನಾಭಪ್ರಿಯಾಂ ದೇವೀಂ ಪದ್ಮಾಕ್ಷೀಂ ಪದ್ಮವಾಸಿನೀಂ ಪದ್ಮವಕ್ತ್ರಾಂ ಪದ್ಮಹಸ್ತಾಂ ವಂದೇ ಪದ್ಮಾಮಹರ್ನಿಶಂ ಪೂರ್ಣೇಂದುವದನಾಂ ದಿವ್ಯರತ್ನಾಭರಣಭೂಷಿತಾಂ ವರದಾಭಯಹಸ್ತಾಢ್ಯಾಂ ಧ್ಯಾಯೇತ್ ಚಂದ್ರಸಹೋದರಿಂ ಇಚ್ಛಾರೂಪಾಂ ಭಗವತಃ ಸಚ್ಚಿದಾನಂದರೂಪಿಣೀಂ ಸರ್ವಜ್ಞಾಂ ಸರ್ವಜನನೀಂ ವಿಷ್ಣುವಕ್ಷಸ್ಥಲಾಲಯಾಂ ದಯಾಲುಮನಿಶಂ ಧ್ಯಾಯೇತ್ ಸುಖಸಿದ್ಧಿಸ್ವರೂಪಿಣೀಂ. ಪದ್ಮನಾಭಪ್ರಿಯಾಂ ದೇವೀಂ ಪದ್ಮಾಕ್ಷೀಂ ಪದ್ಮವಾಸಿನೀಂ ಪದ್ಮವಕ್ತ್ರಾಂ ಪದ್ಮಹಸ್ತಾಂ ವಂದೇ ಪದ್ಮಾಮಹರ್ನಿಶಂ ಪೂರ್ಣೇಂದುವದನಾಂ ದಿವ್ಯರತ್ನಾಭರಣಭೂಷಿತಾಂ ವರದಾಭಯಹಸ್ತಾಢ್ಯಾಂ ಧ್ಯಾಯೇತ್ ಚಂದ್ರಸಹೋದರಿಂ ಇಚ್ಛಾರೂಪಾಂ ಭಗವತಃ ಸಚ್ಚಿದಾನಂದರೂಪಿಣೀಂ ಸರ್ವಜ್ಞಾಂ ಸರ್ವಜನನೀಂ ವಿಷ್ಣುವಕ್ಷಸ್ಥಲಾಲಯಾಂ ದಯಾಲುಮನಿಶಂ ಧ್ಯಾಯೇತ್ ಸುಖಸಿದ್ಧಿಸ್ವರೂಪಿಣೀಂ. ಪದ್ಮನಾಭಪ್ರಿಯಾಂ ದೇವೀಂ ಪದ್ಮಾಕ್ಷೀಂ ಪದ್ಮವಾಸಿನೀಂ. पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम् इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम् इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम् इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम् इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम् इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम् इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम् इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम् इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम् इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं। पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्।